ॐ प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यमायुश्च कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्ततृतीयकं तृतीयकृष्णपिङ्गाक्षगजवक्रचतुर्थकं लम्बोदरं पञ्चमं च षष्ठमिकटमेव च सप्तं विघ्नराजेन्द्रधूम्रवर्णं तथाष्टमं नवं भालचन्द्रं च दशं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्धय पठेन्नरः न च विघ्नभयं तस्य सिद्ध सर्वकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षडर्भिमार्षे फलं लभेत सवस्त्रिन सिद्ध लभेत नात्र संशयः अष्टभ्यो ब्राह्मणेभिः लिखित्वा यः समर्पयेत तस्य विद्या भरवेत् सर्वा गणेशस्य प्रसादतः श्रीनारदपुराणे सङ्कटनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णं महा। ॐ श्रीगणेशाय नमः।